హరి ఓం శ్రీమన్నాారాయణీయము ఎనుబది ఏడవ దశకము కుచేలోపాఖ్యానము కుచేల సతీర్థ్యం कुचेलनाम भवतः सतीर्थ्यता गतस्य सान्दीपनि मन्दिरे द्विजः गतस्य सान्दीपनि मन्दिरे द्विजः त्वदेकरागेण धनादि निःस्पृहो त्वदेकरागेण धनादिनिस्पृहो दिनानि निन्ये प्रसमी गृहाश्रमी नि निन्ये प्रसमी गृहाश्रमी कुचेलनामा भवतः स तीर्थ्यतां गतः स सान्दीपनिमन्दिरे द्विजः त्वदेकरागेण धनादिनिःस्पृहो दिनानि निन्ये प्रसमी गृहाश्रमी समानशिलापि तदीयवल्लभा समानशिलापि तदीयवल्लभा तथैव नोचितजयं समेयुषी तथैव चित्तजयं समेयुषी कदाचिदुचे बतवृत् ति लब्धये कदाचिदुचे बत वृद्धिलब्धये रमापतिः किं न सखा निषेव्यते रमापतिः किं न सखा निषेव्यते समानशिलापि तदीयवल्लभा तथैव नो चित्तजयं समेयुषी दूचे बत बतवृत्तिलब्धये रमापतिः किं न सखा निषेव्यते इति रितोऽयम् प्रिययाक्षुधार्तया इति रितोऽयम् प्रिययाक्षुधार्तया जुगुप्समानोऽपि धने मदा वहे जुगुप्समानोऽपि धने मदा वहे तदा त्वदालोकन कौतुकाद्ययौ तदा त्वदालोकन कौतुकाद्ययौ हन् पटान्ते पृथुकानुपायनम् वहन् पठान्ते पृथुकानुपायनम् इति रितोऽयं प्रियया क्षुधार्तया जुगुप्समानोऽपि धने मदवहे तदा त्वदा लोको न कौतुकाद्ययौ हन् पठान्ते पृथुकानुपायनम् गतोयमाश्चर्यमयीं भवत्पुरीं गतोयमाश्चर्यमयीं भवत्पुरीं गृहेषु शै्य भवनं समेयिवान् गृहेषु शै्य भवनं समेयिवान् प्रविश्य वैकुण्ठमिवापनिर्वृतिं प्रविश्य वैकुण्ठमिवापनिर्वृतिं तवातिसम्भावनया तु किं पुनः तवातिसम्भावनया तु किं पुनः गतोऽयमाश्चर्यमयीन् भवत्पुरीम् गृहेषु शैब्य समेईवान। समेयिवान् प्रविश्य वैकुण्ठमिवापनिर्वृतिम् तवातिसम्भावनया तु पुनः प्रपूजितं तं प्रियया च बीजितं प्रपूजितं तं प्रियया च बीजितं करे गृहीत्वा कथय पुरा कृतं गुरु करे गृहीत्वा कथय पुराकृतिं कृतं कृतं यदिन्धनार्थं गुरुद्वारचोदितैः यदि धनार्धं गुरुदारतैः अपर्तु वर्षं तदमर्षिकानने अपर्तु वर्षं तदमर्षिकानने प्रपूजितं तं प्रियया च करे गृहीत्वा कथय पुरा कृतम् यदिन्धनार्थं गुरुदार चोदितैरपर्तु वर्षं तदमर्षिकानने त्रपाजुषोस्मात् पृथुकं बलादथ त्रपाजुषोऽस्मात् पृथुकं बलादथा प्रगृह्यमुष्टौ सकृदासिते त्वया प्रगृह्यमुष्टौ सकृदासि सकृदासिते त्वया कृतं कृतं नन्वीयतेति सम्भ्रमात् कृतं कृतं नन्वीयतेति सम्भ्रमात् रमा किलोपेत्यकरं रुरोधते रमा किलोपेत्यकरं रुरोधते त्रपाजुषोऽस्मात् पृथुकं बलादथा प्रगृह्यमुष्टौ सकृदासिते त्वया कृतं कृतं नन्वियतेति सम्भ्रमाद्रमा किलोपेत्य रुरोधते भक्तेषु भक्ति भक्तेन समानितस्त्वया भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्ने कनिसां महासुखं पुरीं वसन्ने महासुखम् बता परे द्युर्द्रविणं विनाययौ बता परे द्युर्द्रविणं विनायौ विचित्ररूपस्तव खल्वनुग्रहः विचित्ररूपस्तव खल्वनुग्रहः भक्तेषु भक्तेन समानितस्त्वया पुरीं महासुखम् बता परे द्युर्द्रविणं विनाययौ विचित्ररूपस्तव खल्वनुग्रहः यदिह्ययाचिष्य मदास्यदच्युतो यदि ह्ययाचिष्य मदास्य दच्युतो वदामि भार्यां किमिति व्रजन्नसौ वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधिः पुनः त्वदुक्तिलीलास्मितमग्नधिः पुनः क्रमादपश्यन् मणिदिप्रमालयं क्रमादपश्यन् <laughs> मणिदीप्रमालयं यदि ह्ययाचिष्य मदास्यदच्युतो वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधिः पुनः क्रमादपश्यन् मणिदिप्रमालयं किं मार्गविभ्रंस इति भ्रमं क्षणं किं मार्गविभ्रंस इति भ्रमं क्षणं गृहं प्रविष्ट स ददर्शवल्लभां गृहं प्रविष्ट सददर्शवल्लभाम् सखी परितां मणिहेमभूषितां सखी परितां मणिमे सखी परितां मणिहेमभूषितां बुबोधचत्वत्करुणां महाद्भुतां बुबोधचत्वत्करुणां महाद्भुतां किं मार्गविभ्रंस इति भ्रमं क्षणम् गृहं प्रविष्ट सददर्शवल्लभां सखीपरीतां मणिहेमभूषितां बुबोधचत्वत्करुणां महाद्भुतां सरत्नशालासु वसन्नपि स्वयं सरत्नशाला सुवसन्नपि स्वयं समुन्नमद्भक्तिभरोमृतं ययौ समुन्नमद्भक्तिभरो मृतं ययौ त्वमेव मापूरित भक्तवाञ्छितोमेव मापूरित भक्तवाञ्छितो मा मरुत्पुराधीश हरस्वगदान् मरुत्पुराधीश हरस्वगदान् सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरो मृतं ययौ त्वमेव वा मापूरितभक्त वाञ्छितो मरुत्पुराधीश हरस्वमे गदान् कुचेलोपाख्यानमोनु ಎಂಬದ ದಶಕಮೂ ಸು ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಹರಿ ಹಿಓಿ ಓಂ